ततयतु शान्तिर्विश्वेदेवाः शान्तिर्ब्रह्म शान्तिः सर्वभूतेषु शान्तिः शान्तिरेव शान्तिः मनसि राजकं वर्षति वर्षि वचसि कर्मणि भूयात् पत्रिमयं सर्वं स्वामिनारायण प्रभो चन्द्रमपाकर्तुं सुखबन्धाक्तये पुनः धर्मबन्धमयं सूत्रं मणिबन्धेषु भज्यते आज्ञया भज्यते गुणं निष्ठया भज्यते. And you can wear the gloves and take the brick and this helmet and keep it on the side. Okay. Side. Yeah. Okay. Station.
like this video, please subscribe to our channel. SQ Kitchen. Bye bye. See you next video.